वनस्पतिर्भवैर्दिव्यैर्नानागन्धैः ससंयुतम् आग्रह्यं सर्वदेवानां धूपोऽयं प्रदोह्यतान्। प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा। घोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः शुद्धाचमनीयो समर्पयामि। ओम नमो भगवते रुद्राय। ओम नमस्ते रुद्रमन्यवभूतोतैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। या तैषु शिवतमा शिवं बभूव ते धनुः शिवा सर्व्या यातवत ज्ञानो रुद्रमृडया या ते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिसन्तापिचाकशीः यामिषङ्गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रदाङ्कुरुमाहि गोषीः पुरुषं जगतो शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगो सुमना असतु हत्यवोचदति भक्ताः प्रथमो दैव्योऽपिचगो अहेकुश्च सर्वाण्यम्भयन् सर्वाश्च यातु धान्यः असो यस्ताम्रो अरुणोत उभ्रुस्वमङ्गलः ये चेमागो रुद्रा अवितो दिक्षु स्थिताः सहस्रशो वैशाखो जेड ईमहे असय्यापसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशं नदृशन्नुदहार्यः उतैनं विश्वाभूतानि सदुष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अधोजेयस्य सत्त्वानो हन्तेभ्यो कर्णमः प्रमुञ्च तन्मनस्त्वमुभयोरात्मयोज्यां यास्ते ते हस्तैषवः पराता भगवो वप अवतत्य तनुस्त्वगो सहस्राक्ष वृष्णियं भव वाजव्यसङ्घदे क्षीरणा स्थापयामि दधिग्रावर्ण अकारुषो औनि दधिग्रावर्ण अकारुषो जिष्णोरस्यस्य वाजनः सुरभिनो मुखाकरद्दधिना स्थापयामि दधिग्रावर्ण अकारुषं जिष्णोरस्यस्य वाजनः पोसेणि అయ్యా పోసేయండి శుక్ర ఇంక చాలు పాలు పక్కన పెట్టేసేయి అయిపోయింది శుక్రమసి జ్యోతిరసేవోత్పున శుక్ర మధువాతారుదాయతే తేనే మధువాతారుదాయతే మధుక్షరంతి సింధవః మాధ్వీర్నో సంతోషసే మధుజ్యోరస్తునన మధునా స్థాపయామి మధునా స్థాపయామి स्वादुर्भवस्तु दिव्याय जन्मने पंचदार स्वादुर्भवस्तु दिव्याय जन्मने स्वादुरिन्द्राय स्वहवेतु नाम्ने शिक्रियास्तापयामि या परणे ध्यानो समर्पयामि आवाहयामि आवाहनो समर्पयामि हस्तयोः अर्घ्यों समर्पयामि पादयोः पाद्यों समर्पयामि औपचारिक स्नानो अभोजस्ताम्रोऽरुणोपमपृष्ठमङ्गलः ये चेमागो रुद्रा अभितो दीक्षस्थिताः सहस्रशो वैशाखोजेन इमहे अभय्यावसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतानि सदुष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अधोजेयस्तु सत्त्वानोऽहं तेभ्यो कर्णमः प्रमुञ्च तन्मनस्त्वमुभयोरात्मयोज्यां याश्च ते हस्तैषवः पराता भगवो वप अवतत्य तनुस्त्वगो सहस्राक्षसुते सुते निजेय श्रीयाणामुखादिभोनस्तुमना बला नित्यन्तनप्रपर्तिनो विशल्यो बालवागो उता अनेशन्नस्य जव आपुलश्चर्गन्धरे याते द्रमेस्तमास्ते बभूवतेन्द्रो तयास्मान् विश्वतत्त्वमयक्ष्मया परिपूजा
नमस्ते अस्त्वायुधायानाथताय दुष्टवे उपाभ्यामते नमो बाहुभ्यां च वदन्मने परिचेतन्मनो हेतिरस्मान् प्रणक्त विश्वदा अघोजयसुदिक्तवारे अस्मन्निदेहितो नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिलाग्ने कालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय नारायणाय श्रीमन्महादेवाय नमः। शिक्षसे योवश्यपतमोर्चः तस्य भाजयित्यानः उषधीरिव मात्राः तस्मानङ्गमामभोजस्यक्षयाय जन्मदा आपूजनयदाचनः इति शुद्धोदकस्नानो समर्पयामि। आप्यायस्व समेतु ते विश्वतस्वामवृष्टयो आप्यायस्व समेतु ते विश्वतस्वामवृष्टयं भवादित्यसङ्गते सद्यो जातं प्रपत्यामि सद्यो जाताय वै नमो नमः भवे भवेनादि भवे भवस्त्वमान् भवोद्भवाय नमः इति क्षीरेण स्नापयामि। सुरभिनो मुखाकरत्प्रण आयोगोषदार्जतो वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। त्वच्छत्रेण पवित्रेण वसोः सूर्यस्य रश्मिभिः इति आद्यस्नानौ समर्पयामि। सिद्धोदकस्नानं समर्पयामि। ते मधुक्षरन्ति सिन्धवः माध्वीर्णस्तन्भोषधेः मधुनक्तमुतोषसि मधुमत्पार्थिवगोरजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागमस्तु सूर्यः स्वादुः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय स्वहवेतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागो अदाभ्यः इति चक्रस्नानो समर्पयामि। पुष्पिने बृहस्पतिप्रसूतास्तानो मुञ्चन् भगोहसा इति परोदकस्नानो समर्पयामि। श्रीवल्लीदेवसेना समेत नागेन्द्र सुब्रह्मण्यस्वामिने नमः इति पञ्चामृतस्नानो समर्पयामि। मे दीतिश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च वा आदितञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे परञ्च म ओजश्च मे सहश्च म आजुश्च मे जरा च म आत्मा च मे तनूश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थानि च मे परोघोष च मे शरीराणि च मे ज्येष्ठ्यञ्च म आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे चेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वस्मा च मे त्रागुजा च मे वृद्धञ्च मे वृद्धिश्च मे सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे वसश्च मे त्वसश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्यमानञ्च मे सूक्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुखञ्च मे सुपदञ्च मरुद्धञ्च मरुद्धिश्च मे क्लुप्तञ्च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे ऊर्च मे सुनृता च मे पजश्च मे रसश्च मे घृतञ्च मे मधुच मे शक्तिश्च मे सपीतिश्च मे कृषिश्च मे कृष्टिश्च मे जैत्रञ्च वा औद्भिद्यञ्च मे रगिश्च मे राजश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे बहुच मे भूजश्च मे पूर्णञ्च मे पूर्णधरञ्च मे क्षतिश्च मे कूजभाश्च मे अर्णञ्च मे क्षुश्च मे व्रीहयश्च मे जवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे कल्पाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवस्य मे नवस्य मे श्यामकाश्च मे नीमाराश्च मे अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे जगताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे सीसञ्च मे त्रिपुष्य मे स्यावञ्च मे लोहञ्च मे क्तिश्च वा आपश्च मे विरुद्धश्च मौषधयश्च मे कुष्ठपत्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च युक्तेन कल्पन्ताम्
वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसुच मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मयेवश्च मयितिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे स्पिनो च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे दिगौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अघोषुश्च मे रश्मिश्च मे राभ्यश्च मेऽधिपतिश्च वाघोषुश्च मे अन्तर्यामश्च म इन्द्रवायवश्च मे मैत्रावरणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्दी च म आग्रेणश्च मे वैश्वदेवश्च मे आग्रेणश्च मे ध्रुवश्च मे वैश्वानरश्च मृतग्राश्च मे दिग्राह्याश्च मे इन्द्राग्निश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पूष्णश्च मे पात्नीपदश्च मे हारीयोचनश्च मे युध्मश्च मे बर्हिश्च मे वेदिश्च मे दिष्णियाश्च मे सुसश्च मे सुवसाश्च मे ग्रावाणश्च मे स्वरवश्च मौपरवाश्च मे दिशवने च मे द्रोणकलशश्च मे वायव्यान् च मे पूतबुद्ध्यम आदवनीयश्च म आग्नेयत्तञ्च मे हविर्दानञ्च मे गृहाच्च मे सदश्च मे पुरोडाशाश्च मे पशताश्च मे बभृतश्च मे स्वगाकारश्च मे ॐ स्कन्दाय नमः गुहाय नमः षण्मुखाय नमः प्रभवे नमः पिङ्गळाय नमः शशिवाहनाय नमः षण्मुखाय नमः शक्तिधराय नमः तारकासुरसंहारिण्ये नमः राक्षसबलविमर्दनाय नमः प्रस्तुताय नमः उन्मत्ताय नमः देवसेवापतये नमः प्रज्ञाय नमः देवसेनापतये नमः प्रज्ञाय नमः कृपालिने नमः भक्तवत्सलाय नमः उमासुताय नमः शक्तिधराय नमः ॐ कुमाराय नमः ॐ सेनान्ये नमः ॐ अग्निजन्मन्ये नमः ॐ विशाखाय नमः ॐ शङ्करात्मजायिने नमः ॐ शिवस्वामिन्ये नमः ॐ गणस्वामिन्ये नमः ॐ सर्वस्वामिन्ये नमः ॐ सनातनायिने नमः ॐ अनन्तशक्तये नमः ॐ अक्षोभ्यायिने नमः ॐ स्वामिनाग्रेयं सर्वदेवानां दोषो यमतिर्यदां धूपं दीपानन्तरं गैशुद्धाचमनीयं नराभागं ओम प्राणाय स्वाहा पानाय स्वाहा ध्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा शुद्धाचमनीयं मध्ये मध्ये उदकपानीयं समर्पयामि ताम्बूलं प्रतिगृह्यतां घोरेभ्यो घोरेभ्यो हर नमः पार्वतीपदये हर हर महादेव स्वाहा स्वाहा ॐ क्लीं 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 ॐ गणपतये वरवरद सर्वजन्मे अभिमानाय स्वाहा स्वाहा ॐ क्लीं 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 ॐ गणपतये वरवरद सर्वजन्मे अभिमानाय स्वाहा स्वाहा ॐ क्लीं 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 ॐ गणपतये वरवरद सर्वजन्मे अभिमानाय स्वाहा स्वाहा ॐ क्लीं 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 ॐ गणपतये वरवरद सर्वजन्मे समानाय स्वाहा स्वाहा ॐ क्लीं क्लीं ॐ गणपतये वरवरद सर्वजन्मे समानाय स्वाहा स्वाहा ॐ क्लीं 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 ॐ गणपतये वरवरद सर्वजन्मे समानाय स्वाहा स्वाहा ॐ क्लीं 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 ॐ गणपतये वरवरद सर्वजन्मे समानाय स्वाहा स्वाहा ॐ क्लीं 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 ॐ गणपतये वरवरद सर्वजन्मे समानाय स्वाहा स्वाहा ॐ क्लीं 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 ॐ गणपतये वरवरद सर्वजन्मे समानाय स्वाहा स्वाहा ॐ क्लीं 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 ॐ गणपतये वरवरद सर्वजन्मे समानाय स्वाहा स्वाहा
सम्प्राप्ते गुर हवनाञ्च कारयेत् गुर ज्ञानो प्रवक्ष्यामि मम बुद्धि धीरोप शान्तये हरिश्चेदो सम्प्राप्ते गुरु हवनाञ्च कारयेत् गुरु ज्ञानो प्रवक्ष्यामि मम पुत्र धीरोप शान्तये చెప్పండి శుక్ర హరిశ్చేదు సంప్రాప్తే శుక్ర హవనాంచ కారయే శుక్ర జ్ఞానం ప్రవక్ష్యామి మమ సకల పత్ని తీరోప శాంతయే సంప్రాప్తి శని హవనాంచ కారయేత్ శని జ్ఞానం ప్రవక్ష్యామి మమ ప్రాణ పీడోప శాంతయే నువ్వు తీసుకోండి శాంతయే ఓం గజాన చిత్రాభవదోతి సంప్రాప్తే కేతు హవనాంచ కారయేత్ కేతు జ్ఞానం ప్రవక్ష్యామి మమ సకల జ్ఞాన తీరోప శాంతయే కేతు ఆదిత్యనో గ్రహదేవతాయ మహాగణపతి ఆదిత్యనో గ్రహదేవతాయ మహాధూం ప్రకల్పయామి గ్రహదేవతాయ మహాధూం ప్రకల్పయామి ఆదిత్యనో గ్రహదేవతాయ మహా నైవేద్యం ప్రకల్పయామి నమస్కారం ఓం నమో అస్తు సర్పే ఓం నమో సర్పేభ్యో ఏకేత ప్రతిమయే అంతరిక్షయే దివ్యేభ్యో సర్పేభ్యో నమస్కారం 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 ఆదివర్కదాయ నమస్కారం నమస్కారాయ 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 స్వాహ భువ స్వాహ వాయవైర నమః శుభ స్వాహ సూర్యాయ నమః ఓం మోర్ధ స్వాహ సత్రామ ప్రియాణి అస్సామి